Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yoga, shlokas 41 and 42. Vyavasayatmika buddhihi ekeha kuru nandana bahushakha hyanantascha buddhayo vyavasayinam yamimam pushpitam vacham pravadantya vipaschitah वेदवादरताः पार्थ नान्यदस्तीति वादिनः। व्यवसायात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ वेदवादरताः पार्थ नान्यदस्तीति वादिनः नान्यदस्तीति वादिनः। हरिः ओम्।